ॐ नमो भगवते वासुदेवाय श्री विष्णु सहस्रनाम स्तोत्रम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेहि पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिम् यस्य द्विरदभक्त्राद्याः पारिषद्याः परस्मृतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे सच्चिदानन्दरूपाय कृष्णया क्लिष्टकारिणे नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे समाधिनिलयं मुनिः सहस्रमूर्तेः पुरुषोत्तमस्य सहस्रनेत्राननपादबाहो सहस्रनाम्नां तवनं प्रशस्तं निरुच्यते जन्मजरादिशान्त्यैः श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वतः युधिष्ठरश्चान्तनवं पुनरेवाभ्यभाषत युधिष्ठर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कवच्यन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन् मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः शततोद्धितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं स
सर्वभूतभवोद्भवम् येष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षीं स्तवैरक्षेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पाप भयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णोर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुतः अमृतां सुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य श्यान्त्यर्धे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं वकेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् न्यासः अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनः स्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीटकम् शान्यधन्वागदादर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे श्रीसहस्रनामजपे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविरसत्सैकते मौक्तिकानां मालाक्षुप्तासनस्थः स्फटिकमणिनिभैः मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीया दरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णवासाः
शिरोज्योर्मुखमभिदहनो यस्य वास्तेयमग्निः अन्तःस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगी हृद्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवस्ताङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलं कृतं चन्द्राननं चतुर्बाहुं श्रीवश्चाङ्कितवक्षसं रुक्मिणी सत्यभावाभ्यां सहितं कृष्णमाश्रये इति उत्तरपीठिका समाप्तः स्तोत्रम् हरिः ॐ विश्वं विष्णुर्वचत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरजेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भक्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुः स्वष्ठा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः
हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विस्वरेताः प्रजाभवः अहसंवत्सरो व्याडः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिस्मृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुः वरारोः महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुः जगदादिजः अनघो विजयो जेता विस्मयोनिः पुनर्वसुः उपेन्द्रो वामरः प्रांसु अभोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोष्टाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादिदृत् महेश्वानो महीभक्त श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमास्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पति रुदारधी अग्रणीः ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः
अहह संवत्त को वन्ही अनिलो धरणी धरह सुप्रसादह प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुः जन्मनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धादः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर् वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाङ्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः बुद्धः स्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् शिष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुः महीधरः अच्युतः प्रधितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिः रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समतिञ्जियः अक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् अमितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः
संस्थानः स्थानदो ध्रुवः परधिः परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः मृदुः हिरण्यगर्भः शत्रुभ्यो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो भूः धर्मयोपो महामकः नक्षत्रनेमी नक्षत्री क्षमः क्षामः समीहनः यज्ञयिज्यो महेर्जस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत् वश्चरो वश्चरो वश्चि रत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुषोत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्बो निधिः अनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दोऽनन्दनोऽनन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः
varuno varuno vrukshah pushkaraksho mahamanah bhagava bhagahanandi paramali harayudhah aditya jyotiraditya sahishnuh gati sattamah sudhanva khanda parasuh daruno dravina pradah divakspruksarva drubhyaso vachaspati rayonijah trisama samagah sama nirvanam bheshajam vishak sanyasa krucha mahasyanto nishta shantihi parayanam subhangah shantidah srashta kumudah kuvadeshayah gohito gopatir gopta vrushabhaksho vrushapriyah anivarti nivruttatma sankshepta kshema krucchivah srivatsavakshah srivasah srivatih srimatambarah sridah srisah srinivasah srinidhih srivibhavanah sridharah srikarah shreyah Sriman Lokatraya Shreyaha Svakshaha Svangaha Satanamdo Namdir Jyotir Ganeshwaraha Vijitatma Vidheyatma Satkirtir Chinna Samsayaha Udinaha Sarvatachakshuhu Anishaha Shashvatasthiraha Bhushayo Bhushano Bhuti Visokaha Sokanashanaha Archishmanarchitaha Kumbho Vishuddhatma Visodhanaha Aniruddho Pratiradaha Pradyumnomita Vikramaha Kalane Vihiraha Saurihi Surajaneswaraha Trilokatma Trilokesaha Kesavaha Kesiha Harihi Kamadevaha Kamabalaha Kami Kamtaha Krutagamaha Anirdesya Vapuhu Vishnuhu Vironamto Dhananjayaha Brahmanyo Brahmakrut Brahma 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 Vivardhanaha Brahmavit Brahmano Brahmi Brahmagnyo Brahmana Priya Mahakramo Mahakarma Mahateja Mahoragaha Mahakratuhu Mahayajva Mahayagno Mahavihi Stavyaha Stavapriyaha Stotram Stutihi Stotarana Priyaha Purnaha Purajita Punyaha पुण्यकीर्तिरनामयः मनोजवस्थिर्दकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः Suraseno Yadusrishtah Sannivasah Suyamunah Bhutavaso Vasudevah
sarvasu nirayo nadaha darpaha darpado drupto durdharodha parajitaha vishvamurtihi mahamurtihi deeptamurtiramurtimaan anekamurtiravyaktaha setamurtisyatananaha yeko naikaha stavaha kaha kim yattat padamanuttamam lokabandurlokanado madhavo bhaktavastalaha subarnavanno hemambo varangaschandanangadi viraha vishayaha sunyo grutasi rachalaschalaha amani manado manyo lokaswami trilokadhrik sumedha medhajo dhanyaha satyamedha dharadharaha tejo vrusho jyutidharaha sarvasastra vrutambaraha pragraho nigraho vyagro naikasrumbo gadagrajaha chaturmurtihi chaturbahuhu chaturvyuhas chaturgatihi chaturatma chaturbhavah chaturvedavidekapat sabhavarto nivruttatma durjayo duratikramah durlabho durgamo durgo duravaso durariha subhango lokasarangah stutantu stantu vardhanah indrakarma mahakarma krutakarma krutagamah mudbhavah sundarah sundo ratnanavah sulochanah arko vajasanah srungi jayantah sarvavijayi suvarna bindurakshobhyah sarvavagisvareswarah mahahrado mahakarto mahabhuto mahanidhih kumudah kumdarah kumdah parjanyah pavano nilah amrutaanso amrutavapuh sarvajnah sarvato mukhah sulabhah subratah siddhah shatrujit shatrutapanah nyagrodho dumbharo asvedhah chanurandra nishodhanah sahasrachih saptajihvah saptaidhah saptavahanah amurtinanaghochincho bhayakrudbhayanasanah anurbruhatrusah sthulo gunabhrunnirguno mahan adhrutah svadhrutah svasyah pragvamso vamsavardhanah bharabhrutkadhito yogi yogisah sarvakamadah ashramah shramanah kshamah suparno vayuvahanah dhanurdharo dhanurvedo dando damayita damah aparajitah sarvasaho niyanta niyamo
Namaha Satyavan Satvikaha Satyaha Satyadharma Parayanaha Abhiprayaha Priyanholaha Priyakrut Pritivardhanaha Vihayata Gatir Jyotihi Surujir Huta Bhug Vibhuhu Ravir Vilochanaha Suryaha Savita Ravilochanaha Ananto Huta Bhug Bhokta Sukhado Naikado Grajaha Anirvinnaha Sadavarshi Lokadhishtana Madhutaka Sanat Sanatana Tamaha Kapilaha Kapilavyayaha Swastidaha Swastikrut Swasti Swasti Bhuk Swasti Dakshinaha Araudraha Kundali Chakri Vikramojita Sasanaha Sabdadigaha Sabdasaha Sisiraha Sarvarikaraha Akruraha Pesalo Daksho Dakshinaha Kshaminamvaraha Vidvattamo Vitabhayaha Punyasravana Kirtana Uttarano Dushkrutiha Punyo Dusvapnanasanaha Viraha Rakshanaha Santo Jeevanaha Paryavastitaha Ananta Rupo Ananta Srijita Vanyor Bhayapaha Chaturasro Gabhiratma Vidiso Vyadiso Disaha Anadir Bhubhuvo Lakshmihi Subiro Ruchirangadaha Janaro Jana Janmadir Bhimo Bhima Parakramaha Adhara Nilayodhata Pushpahasaha Prajagaraha Udvagaha Satvadhacharaha Pranadaha Pranavaha Panaha Pramanam Prana Nilayaha Pranabhrut Prana Jeevanaha Tattvam Tattva Videkatma Janma Mrutyu Jaratigaha Bhurbhuvaha Swastarustaraha Savita Prapitamaha Yagno Yagnavatir Yajva Yagnyango Yagnavahanaha Yagnabhrut Yagnakrut Yagni Yagnabhut Yagnasadhanaha Yagnantakrit Yagnagukhya Manna Mannada Yevacha Atmayonihi Swayam Jato Vaikhanaha Samagayanaha Devakinandanaha Srashta Kshitisaha Papanasenaha Semka Brunnandaki Chakri Sanya Dhanva Gadadaraha Radhangapani Rakshobhyaha Sarva Praharana Yudhaha Sri Sarva Praharana Yudhav Om Namah Iti Vanamali Gadi Sarangi Simkhi Chakri Chanandaki Sriman Narayano Vishnu Vasudevo Bhi Rakshatu Sri Vasudevo Bhi Rakshato Namayiti Phalasrutihi Yitidam kirtaniyasya
केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां अशेषेण प्रकीर्तितम् ययिदं शृणुयान् नित्यं यच्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेण च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्माद्धी प्राप्नुयात् धर्मः अर्धाद्धी चार्धमाप्नुयात् कामानवाप्नुयात् कामी प्रजाद्धी चाप्नुयात् प्रजा भक्तिमान्यः शतोत्थाय शुचिसद्गतमानतः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगो द्युतिमान् बलरूपगुणान्वितः रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नमापदः दुर्गान्यतितरत्यासु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीयानः श्रद्धाभक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च माश्चर्यम् न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः सच्चन्दाकनक्षत्रा खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्याः शिल्पादिकर्म च
वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवं नमः इति अर्जुनं वाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दना श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमः इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु तवों नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहम् प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुभावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः सहस्रकोटि युगधारिण ॐ नमः इति संजय उवाच यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयं तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियन्वा बुद्ध्यात्मना वा प्रकृते स्वभावः करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि।
इति श्री महाभारते शतसहस्रिकायां संहितायां वैयासिक्यां अनुशासनपर्वान्तर्गत अनुशासनिकपर्वणि मोक्षद्वारे भीष्मयुधिष्ठिरसंवादे श्रीर्विष्णोर्दिव्य सहस्रनामस्तोत्रं नामैकोन पञ्चशताधिकशततमोऽध्यायः इति श्री विष्णुसहस्रनामस्तोत्रं समा